नमो नमः सर्वेभ्यो। अहमिदानीं तावत् मङ्गलाचरणात्मकमेकं श्लोकं यत् साहित्यदर्पणेऽस्मिन् विद्यते तद् वक्तुं कामये। शरदिन्दुसुन्दरुचिश्चेतसि सा मे गिरां देवी अपहृत्यतमः सन्ततमर्थानखिलान् प्रकाशयतु। अत्र तावद्विश्वनाथेन स्वीयग्रन्थस्य सन्निबद्धोऽयं मङ्गलाचरणं, यस्यार्थः भवति शरदिन्दुसुन्दररुचिः सा गिरां देवी सन्ततं तमः अपहृत्य अखिलान् अर्थान् मे चेतसि प्रकाशयतु इति श्लोकस्य अन्वयः। इत्युक्ते शरदि इन्दुः शरदेन्दुः सुन्दरश्चासौ रुचिः सुन्दररुचिः एवञ्च शरदिन्दुः इव सुन्दररुचिः इति शरदेन्दुसुन्दररुचिः तादृशा या गिरां देवी। गिराम् इत्युक्ते वाण्याः देवी, सा सन्ततं सम्पूर्णमपि तमः अपहृत्य विनाश्य दूरीकृत्य सर्वान् अखिलान् अर्थान् मे चेतसि चित्ते प्रकाशयतु इति।